നിപാതാനധികൃത്യ സാമാന്യേന യദ് വക്തവ്യം തദുക്തം. ഇദാനീം നിപാതാനാം ദ്യോതകത്വം പ്രതിപദ്യത്തെ. അനുഭൂയത്തെ സുഖം സാക്ഷാത്ക്രിയത്തെ ഗുരുഃ ഇത്യാദൗ നിപാതാനാം ദ്യോതകത്വേന അനുഭവ സാക്ഷാത്കാരരൂപ ഫലയോഃ ധാത്വർത്ഥത്വേന സകർമ്മകത്വം. അനുഭൂയത്തെ സുഖം തത്ര അനു ഇതി നിപാതഃ ഭൂധാതുഃ സുഖമിതി കർമ്മ. ദേവദത്തഃ സുഖം അനുഭവതി, ദേവദത്തേന സുഖം അനുഭൂയത്തെ ഇതി കർമ്മണി പ്രയോഗഃ. തത്ര അനു ഇതി നിപാതസ്യ ദ്യോതകത്വം ഫലവാചകത്വം തു ധാതോരേവ ഭൂധാതോരേവ ഫലവാചകത്വം. ഭൂധാതോഃ ഫലവാചകത്വാത് ധാത്വർത്ഥ വ്യധികരണ ഫലവാചകത്വം ഭൂധാതോഃ അസ്തി ഇതി വ്യാപാര വ്യധികരണ ഫലവാചകത്വം ഭൂധാതോഃ തത്ര വർത്തതെ ഇതി തസ്യ സകർമ്മകത്വം സിദ്ധം. ദേവദത്താദിഗതഃ വ്യാപാരഃ സുഖം ഇതി തത്ര ഫലം, അതഃ വ്യാപാര വ്യധികരണ ഫലവാചകത്വം തത്ര അസ്തി ഇതി ഭൂധാതോഃ സകർമ്മകത്വം സിദ്ധ്യതി. സകർമ്മകത്വേന ച അനുഭൂയത്തെ സുഖം ഇതി കർമ്മണി പ്രയോഗശ്ച സിദ്ധ്യതി. തദ്വദേവ സാക്ഷാത്ക്രിയത്തെ ഗുരുഃ. സാക്ഷാത് ഇതി നിപാതഃ കൃഞ്ഞ് ധാതുഃ ഗുരുഃ കർമ്മ. സാക്ഷാത്ക്രിയ ദേവദത്തഃ ഗുരും സാക്ഷാത്കരോതി, ദേവദത്തേന ഗുരുഃ സാക്ഷാത്ക്രിയത്തെ ഇതി കർമ്മണി പ്രയോഗഃ. തത്രാപി ഉപസർഗസ്യ ദ്യോതകത്വാത് ഉപസർഗസ്യ പ്രത്യേകം വാചകത്വം നാസ്തി, വാച്യാർത്ഥഃ ഉപസർഗസ്യ നിപാതസ്യ നാസ്തി. തസ്യ ദ്യോത്യർത്ഥത്വാത് സാക്ഷാത്കാരരൂപാർത്ഥഃ കൃഞ്ഞധാതോരേവ. സാക്ഷാത്കാരരൂപാർത്ഥഃ കൃഞ്ഞധാതോരേവ. തത്ര ഗുരു കർമ്മ കർമ്മണി പ്രയോഗഃ സാക്ഷാത്ക്രിയത്തെ ഗുരുഃ ഇത്യാദി സിദ്ധം ഇതി. ഏവം ച ഉക്തസ്യ അയം അർത്ഥഃ അനുഭൂയത്തെ സുഖം ഇത്യത്ര ഇതി കർമ്മണി പ്രയോഗ ആവശ്യകഃ. സാക്ഷാത്ക്രിയത്തെ ഗുരുഃ ഇത്യപി കർമ്മണി പ്രയോഗഃ. തത്ര സുഖസ്യ ഗുരോഃ ച കർമ്മത്വം വക്തവ്യം. സുഖസ്യ ഗുരോഃ ച കർമ്മത്വം വക്തവ്യം. തദാനീമേവ വ്യാപാരവ്യധികരണ ഫലവാചകത്വം ധാതോഃ സിദ്ധ്യതി, അതേവ സകർമ്മകത്വം സിദ്ധ്യതി. യദി അനു സാക്ഷാത് ഇത്യാദീനാം വാചകത്വം തർഹി സാക്ഷാത്കാരരൂപവാചകത്വം സാക്ഷാത് ഇതി ശബ്ദസ്യ അനുഭവരൂപവാചകത്വം അനു ഇത്യസ്യ ഇത്യുച്യത്തെ തർഹി തത്ര സകർമ്മകത്വം ന സ്യാത് കർമ്മണി പ്രയോഗോപി ന സ്യാത്. അതഃ നിപാതാനാം ദ്യോതകത്വമേവ വക്തവ്യം ഇത്യുച്യത്തെ. അനുഭൂയത്തെ സുഖം സാക്ഷാത്ക്രിയത്തെ ഗുരുഃ ഇത്യാദൗ നിപാതാനാം അനു സാക്ഷാത് ഇതി നിപാതയോഃ ദ്യോതകത്വേന അനുഭവ സാക്ഷാത്കാരരൂപ ഫലയോഃ ധാത്വർത്ഥത്വേന. അനുഭവരൂപം ഫലം ഭൂധാതോരേവ, സാക്ഷാത്കാരരൂപം ഫലം കൃഞ്ഞധാതോരേവ ഇത്യതഃ തത്ര സകർമ്മകത്വം സിദ്ധം. കർമ്മസപ്ഞാർത്ഥ അന്വയ്യർത്ഥ അർത്ഥകത്വം സകർമ്മകത്വം ഇതി നിഷ്കൃഷ്ടമതേപി ഫലാശ്രയതയാ കർമ്മസപ്ഞകസ്യ ധാത്വർത്ഥഫലേ ഏവ അന്വയ ഔചിത്യേന ദ്യോതകത്വം ആവശ്യകം. ഇതാനീമയം സംശയഃ. വ്യാപാരവ്യധികരണ ഫലവാചകത്വം സകർമ്മകത്വം ധാത്വർത്ഥ വ്യാപാരവ്യധികരണ ഫലവാചകത്വം സകർമ്മകത്വം ഇതി സകർമ്മകത്വലക്ഷണേ പൂർവോക്തം യുക്തം. പരന്തു തത്ര ഗ്രന്ഥകാരേണ വ്യാപാരവ്യധികരണ ഫലവാചകത്വം സകർമ്മകത്വം ഇത്യസ്യ സ്ഥാനെ കർമ്മസപ്ഞക അർത്ഥ അന്വയ്യർത്ഥകത്വം സകർമ്മകത്വം ഇതി പൂർവമേവ ഉക്തം.
कर्मसंज्ञार्थक अन्वय्यर्थकत्वं सकर्मकत्वम् इत्युक्तं। तत्र कर्तुरीप्सितं कर्म अधिशिंस्तासां कर्म इत्यादि सूत्रैः कर्मसंज्ञा विधीयते। तत्र कर्मसंज्ञायाम् अन्वय्यर्थकत्वं सकर्मकत्वम् इति स एव पक्षः निष्कृष्टपक्षः इत्युच्यते। अतएव तत्र भूम्यादेः कर्मत्वं सिद्ध्यति इत्यादिकं तत्र प्रतिपादितम्। एवं निष्कृष्टमतस्वीकारेऽपि फलाश्रयतया कर्मसंज्ञकस्य फल आश्रयः भवति कर्मः, फलाश्रयः भवति कर्म। तादृश फलाश्रयस्य कर्मतया कर्मसंज्ञकस्य धात्वर्थफले एव अन्वयो वक्तव्यः। धात्वर्थफले एव कर्मणः अन्वयो वक्तव्यः। एवञ्च फलं धात्वर्थः इत्येव वक्तव्यं। फलं धात्वर्थः न तु निपातार्थः। निपातस्य द्योतकत्वम् एवेति। सर्वस्मिन्नपि पक्षे व्यापारव्यतिकरणफलवाचकत्वं सकर्मकत्वम् इति पक्षे निष्कृष्टपक्षः इति यदुक्तं तस्मिन्नपि पक्षे फलस्य किम् आवश्यकं? धातोः फलवाचकत्वम् आवश्यकं। तथापि तत्र फलाश्रयस्य कर्मत्वं सिद्ध्यति इति। तथा च निपातानां द्योतकत्वमेवेति। द्योतकत्वं च स्वसमभिव्याहृत पदनिष्ठ वृत्त्युद्बोधकत्वं। तथा च अत्र उक्तं निपातानां द्योतकत्वम् इति। द्योतकत्वं नाम कः पदार्थः? द्योतक इत्यस्य अर्थः कः इति जिज्ञासायाम् उच्यते। द्योतकत्वं च स्वसमभिव्याहृत पदनिष्ठ वृत्त्युद्बोधकत्वं। स्वशब्देन निपातानां ग्रहणं। यस्य द्योतकत्वम् इष्टं तस्य ग्रहणं स्वशब्देन। स्वसमभिव्याहृत पदं समीपस्थं पदं निपातस्य समीपस्थं पदं तद्गत वृत्त्युद्बोधकत्वम् अत्र शक्त्युद्बोधकत्वम्। एवं च स्वशब्देन निपातः गृह्यते। तत्समभिव्याहृतपदं तत्समीपस्थं पदं तस्य या वृत्तिः या शक्तिः तस्य उद्बोधकत्वम्। एवं च दीपस्य प्रकाशकत्वम् इव निपातानां प्रकाशकत्वमेव द्योतकत्वम् इत्युच्यते। अत्र पदार्थाः वर्तन्ते, परन्तु दीपाभावे प्रकाशाभावे पदार्थानां दर्शनं न स्यात्। दीपे आगते तु पदार्थानां दर्शनं स्यात्। तादृशदीपस्य स्थाने अत्र निपातः। निपातार्थं निपातेन यो अर्थः प्रतिपाद्यते सः धातोरेव अर्थः। तस्य प्रकाशकत्वं द्योतकत्वं तदेव शक्ति उद्बोधकत्वम् इत्युक्तं। स्वसमीपवर्तिनः पदस्य या शक्तिः तस्य उद्बोधकत्वमेव तस्य प्रकाशकत्वमेव तस्य द्योतकत्वं व्यञ्जकत्वम् एव केन उच्यते? द्योतकत्वम् इत्यनेन उच्यते। अत एव पूर्वं व्यञ्जनप्रकरणे वैयाकरणानामपि व्यञ्जना स्वीकर्तव्या इत्युक्तं। कुतः वैयाकरणानामपि व्यञ्जना स्वीकर्तव्या इत्युक्तं? व्यञ्जना एव द्योतकशब्देन उच्यते। निपातस्य द्योतकत्वम् इत्युक्तौ निपातः व्यञ्जकः इति बोध्यते। तद्वत् स्फोटस्य व्यञ्जकः ध्वनिः इत्याद्युच्यते। अतः व्यञ्जना वैयाकरणैः स्वीकर्तव्या इत्युक्तं। तदेव अत्र उच्यते। द्योतकत्वं नाम व्यञ्जकत्वम् एव। स्वसमभिव्याहृतं यद् पदं खडा यद् पदं तस्य या शक्तिः पदार्थबोधक शक्तिः तस्याः उद्बोधकत्वं प्रकाशकत्वं द्योतकत्वं निपातस्य इति। द्योतकत्वं च स्वसमभिव्याहृत पदनिष्ठ इत्युक्तत्वात् एतादृश अर्थः निपातत्वेन द्योत्यः अर्थः वस्तुतः कस्यैव समभिव्याहृतपदस्यैव। अतः धातोः अन्यस्य पदस्य वा उद्बोधकत्वम्। अथ प्रायेण एवं वक्तुं शक्यते।
न एतावन्मात्रं निपातस्य अर्थः इति। इदानीं निपातस्य अर्थः द्योतकत्वम् इत्युक्तं। द्योतकत्वं नाम स्वसमभिव्याहृतपदनिष्ठशक्त्युद्बोधकत्वम् इति च उक्तं। न केवलम् एतादृश स्वसमभिव्याहृतपदनिष्ठशक्त्युद्बोधकत्वमेव द्योतकत्वम्, अन्येन प्रकारेणापि द्योतकत्वं भवति। अतः पूर्वोक्तः अर्थः प्रायेण इति वक्तव्यम्। प्रायेण स्वसमभिव्याहृतपदनिष्ठशक्त्युद्बोधकत्वं द्योतकत्वम्, अन्येनापि प्रकारेण द्योतकत्वं भवति इत्युच्यते। क्वचित्तु क्रियाविशेष आक्षेपकत्वं द्योतकत्वं, क्वचित्तु अन्यत्र क्वचित् क्रियाविशेष आक्षेपकत्वं निपातप्रयोगात् निपातबलात् क्रियाविशेषस्य अन्यस्य क्रियायाः आकाङ्क्षा भवति, आक्षेपः भवति। क्रिया आक्षेपकत्वं द्योतकत्वम्। एवञ्च द्वितीयं लक्षणं क्रियाक्षेपकत्वं द्योतकत्वम् इति। क्रियाविशेष आक्षेपकत्वं द्योतकत्वं यथा प्रादेशं विलिखति इत्यादौ विर्मानक्रियाक्षेपकः। प्रादेशं विलिखति इत्युच्यते। प्रादेशं विलिखति, प्रदेशे एव प्रादेशः। प्रादेशं विलिखति इत्युक्तौ विलेखनस्य कर्म स्यात् प्रादेशः, तत्तु अर्थात् न युज्यते। अतः तत्र वि इति निपातस्य मानक्रिया आक्षेपकत्वं, मानक्रिया आक्षेपकत्वं कस्य वर्तते? वि इति निपातस्य वर्तते। तथा च प्रादेशं विमाय लिखति इत्यर्थः। प्रादेशं लिखति इत्यत्र वि इति निपातस्य मानार्थकत्वम्। अतः विमाय इति पदस्य आक्षेपः। वि इत्यस्य मानार्थकत्वं, तस्य मानार्थकत्वात् विमाय इति पदस्य इति क्रियायाः विमानक्रियायाः आक्षेपः। अतः प्रादेशं विमाय लिखति इत्यर्थः सिद्ध्यति। प्रादेशं विमाय लिखति इति अर्थ अवगमात्। अत एव अथ शब्दानुशासनम् इत्यत्र अथ शब्दस्य प्रारम्भक्रिया आक्षेपकत्वं कैयडाद्युक्तं सङ्गच्छते। अत एव क्रियान्तर आकाङ्क्षा, क्रियान्तर आक्षेपकत्वं, क्रियाविशेषाक्षेपकत्वं क्वचित् निपातस्य इत्युक्तं। क्वचित् निपातेन क्रियान्तरम् आक्षिप्यते इत्युक्तं। तत्र प्रमाणमुच्यते। अथ शब्दानुशासनम् इति महाभाष्यकारस्य प्रथमं वाक्यम्। अथ शब्दानुशासनम् इत्युच्यते। तत्र अथ इत्यस्य अथ शब्दः अधिकारार्थः प्रयुज्यते। शब्दानुशासनं नाम शास्त्रम् अधिकृतं वेदितव्यम् इति च भाष्यकारेण उक्तम्। अयं शब्दः अधिकारार्थः प्रयुज्यते। शब्दानुशासनं नाम शास्त्रम् अधिकृतं वेदितव्यम्। शब्दानुशासनं व्याकरणं, व्याकरणशास्त्रम् अधिकृतं वेदितव्यं। शब्दानुशासनम् इति आरभ्यते। शब्दानुशासनमत्र आरभ्यते इत्यर्थः। शब्दानुशासनं नाम शास्त्रम् अधिकृतं वेदितव्यम् इत्यस्य शब्दानुशासनम् आरभ्यते इत्यर्थः। तथा च तत्र अथ शब्दः आरम्भबोधकः, आरम्भक्रियाम् आक्षिपति। अथ शब्दः अथेति निपातः प्रारम्भक्रियाम् आक्षिपति। अतः व्याकरणशास्त्रम् आरभ्यते इत्यर्थः। अथ शब्दानुशासनम् इत्यस्य सिद्ध्यति इति कैयडेन उक्तं। तत्र आरम्भशब्दस्य आक्षेपः भवति इति कैयडेन उक्तं। शब्दानुशासनं नाम शास्त्रम् अधिकृतं वेदितव्यमिति भाष्यकारेण च उक्तम्। अतः तत्र क्रियान्तराक्षेपः वर्तते। क्रियान्तराक्षेपः वर्तते इत्यत्र इदं भाष्यमेव प्रमाणम् इति अवत्। आरम्भक्रियाक्षेपकत्वं कैयडाद्युक्तं सङ्गच्छते। क्वचित्तु सम्बन्धपरिच्छेदकत्वं द्योतकत्वं। तृतीयद्योतकत्वं
सम्बन्धपरिच्छेदकत्वमपि द्योतकत्वं सम्बन्धपरिच्छेदकत्वं सम्बन्धभेदकत्वम् इत्युच्यते। यथा कर्मप्रवचनीयानाम् एव एतादृशद्योतकत्वं नाम सम्बन्धपरिच्छेदकत्वरूपं द्योतकत्वं सम्बन्धपरिच्छेदकत्वरूपं द्योतकत्वं कुत्रैव वर्तते? कर्मप्रवचनीयानां विषये एव वर्तते। तत्र कर्मप्रवचनीय नाम किम्? प्रथमं तावत् स्वरादिनिपातम् अव्ययम् इति सामान्येन स्वरादीनां स्वर इत्यादीनां निपातानां च अव्ययसंज्ञा उक्ता। तदनन्तरं निपातकः इत्याकाङ्क्षायां चादयो सत्त्वे प्रादयः इति सूत्रेण चादिगणे पठितानां च ह वै हे है इत्यादि शब्दानां तद्वत् विहाय विहस्य इत्यादि विभक्तिप्रतिरूपकाणां तद्वत् आ इ उ इत्यादि वर्णप्रतिरूपकाणां च चादिगणे पाठात् निपातत्वम् उक्तं, निपातसंज्ञा उक्ता। तदनन्तरं प्रादयः इति सूत्रेणापि अद्रव्यवाचिनां पूर्वत्रापि एवमेव अद्रव्यवाचिनां प्रादीनां निपातसंज्ञा उक्ता। तदनन्तरं प्रादीनामेव उपसर्गाः क्रियायोगे इति सूत्रेण क्रियायोगे प्रादीनाम् उपसर्गसंज्ञा विहिता। गतिश्च इति सूत्रेण तेषामेव क्रियायोगे प्रादीनां गतिसंज्ञापि उक्ता। तदनन्तरं लक्षणेत्थम्भूताख्यानवीप्सासु प्रतिपर्यनवः अनुर्लक्षणे इत्यादि सूत्रैः कर्मप्रवचनीयसंज्ञा उक्ता। कर्मप्रवचनीय इति महासंज्ञाकरणं। महासंज्ञाकरणेन च अन्वर्थसंज्ञा बोध्यते। अन्वर्थसंज्ञा कर्मप्रवचनीय कर्म प्रबोधितवन्तः कर्मप्रवचनीयाः कर्म उक्तवन्तः कर्मप्रवचनीयाः इति भूतकाले अनियर्प्रत्ययः तत्र बहुलग्रहणात् भूतकाले अनियर्प्रत्यये कृते कर्मप्रवचनीयाः इति रूपं। तत्र तादृशकर्मप्रवचनीयानाम् उक्तविध द्योतकत्वं वर्तते। कीदृशद्योतकत्वं? तत्र सम्बन्धपरिच्छेदकत्वरूपं सम्बन्धभेदकत्वरूपं द्योतकत्वं वर्तते। तत्र कर्मप्रवचनीययुक्ते द्वितीया इति कर्मप्रवचनीयेन योगे द्वितीया विभक्तिः विधीयते। तत्र जपम् अनु प्रावर्षत् इति कश्चन उदाहरणम् उच्यते। जपम् अनु प्रावर्षत् तथा च तत्र जपस्य कर्मप्रवचनीयसंज्ञायाम् अनुर्लक्षणे इत्यनेन कर्मप्रवचनीय अनु इत्यस्य कर्मप्रवचनीयसंज्ञायां कर्मप्रवचनीययुक्ते द्वितीया इत्यनेन द्वितीया विभक्तौ जपम् अनु प्रावर्षत् इति रूपं। जपम् अनु इति द्वितीया विभक्तिः। तथा च तत्र लघुमञ्जूषायाम् उक्तं जपस्य वर्षणस्य च मिथः हेतुहेतुमद्भावः वर्तते। जपमनुप्रावर्षत् इत्युक्तौ प्रथमं जपं जातं तदनुक्षणमेव प्रावर्षत् वर्षो जातः। अतः जपवर्षणयोः हेतुहेतुमद्भावः वर्तते। तादृशहेतुहेतुमद्भावद्योतकत्वमेव अनु इति निपातस्य इति। जपमनुप्रावर्षति इत्यत्र जपस्य वर्षणस्य च हेतुहेतुमद्भावः वर्तते। तादृशहेतुहेतुमद्भावमेव द्योतयति अनु इति निपातः इति। एवञ्च तत्र किं वर्तते? सम्बन्धभेदकत्वं सम्बन्ध अवच्छेदकत्वं। तत्र वाक्यप्रतिकारेणापि उक्तं क्रियाया द्योतको नायं सम्बन्धस्य न वाचकः नापि क्रियापरपदाक्षेपी सम्बन्धस्य तु भेदकः इति।
अयमित्युक्तो अयं कः कर्मप्रवचनीयः अयं कर्मप्रवचनीयः क्रियायाः द्योतको न क्रियां न द्योतयति कांश्चित् क्रियां न द्योतयति सम्बन्धस्य न वाचकः सम्बन्धस्य वाचकोऽपि न भवति वाचकत्वनिपादानं नास्ति अतः सम्बन्धस्य वाचकोऽपि न भवति नापि क्रियापदाक्षेपे अथ शब्दानुशासनं प्रादेशं विमादि इत्यादाविव न क्रियापदाक्षेपकत्वं तत्र वर्तते अपितु आक्षेपकत्वं न वर्तते अपितु सम्बन्धस्य भेदकः भवति सम्बन्धस्य भेदकः अत्र सम्बन्धभेदकम् अत्र सम्बन्धः हेतुहेतुमद्भावादि सम्बन्धः तस्य तादृश सम्बन्धस्य बोधकत्वं भवति कस्य अनु इति निपातस्य एवं च निपातानां द्योतकत्वमुक्तं किमुक्तमितः पर्यन्तं निपातानां द्योतकत्वं निपातानां द्योतकत्वादेव अनुभूयते सुखं साक्षात् क्रियते गुरुः इत्यादौ सुखस्य कर्मत्वं गुरोः अपि कर्मत्वं कर्मणि प्रयोगः च सिद्ध्यति इति उक्तं तदनन्तरं द्योतकत्वं नाम किम् इति चेत् स्वसमभिव्याहृतपदनिष्ठशक्त्युद्बोधकत्वम् इति च उक्तं स्वसमभिव्याहृतपदे या शक्तिः तस्याः उद्बोधकत्वं तत्तु प्रायेणैव कीदृश अर्थान्तरमपि वर्तते क्रियाविशेष आक्षेपकत्वमपि द्योतकत्वं क्रियाविशेष आक्षेपकत्वं द्योतकत्वं प्रादेशं विलिखति इत्यत्र मानक्रियायाः आक्षेपकत्वम् अथ शब्दानुशासनम् इत्यत्र आरम्भक्रियायाः आक्षेपकत्वम् इत्युक्तं पुनः अपि अत्र सम्बन्धपरिच्छेदकत्वम् अत्र कर्मप्रवचनीयसंज्ञायाम् उक्तम् एवं त्रिविधः अर्थः भवति कस्य निपातस्य इति निपातानां द्योतकत्वम् एवं सामान्येन वैयाकरणानाम् अभिप्रायः निपातानां द्योतकत्वमेव न तु वाचकत्वम् इति तदानीं तार्किकैः एवम् उच्यते यत्तु तार्किकाः उपसर्गाणां द्योतकत्वं तदितरनिपातानां वाचकत्वं साक्षात् प्रत्यक्षतुल्ययोः इति कोशात् पूर्वोक्त उदाहरणद्वयं साक्षात् क्रियते गुरुः अनुभूयते सुखम् इति तत्र अनु इत्यस्य उपसर्गत्वं तादृश उपसर्गनामकस्य निपातस्य द्योतकत्वमेव अस्तु धातोः सकर्मकत्वसिद्ध्यर्थं तादृशस्थले किमस्तु द्योतकत्वमेव अस्तु साक्षात् क्रियते गुरुः इत्यादौ साक्षात् इत्यादीनां वाचकत्वमेव अस्तु साक्षात् इत्यादीनाम् इत्युक्तौ उपसर्ग इतर निपातानाम् उपसर्गाणां द्योतकत्वमस्तु तेन अनुभूयते इत्यादौ सकर्मकत्वं सिद्ध्यति उपसर्गेतरनिपातानाम् उपसर्गभिन्नानां निपातानां साक्षात् इत्यादीनां निपातानां वाचकत्वमेव अस्तु इति एवं च द्विधा विभज्यते उपसर्गाणां द्योतकत्वम् उपसर्गनिपातानां तु वाचकत्वम् इति तत्र प्रमाणं किमस्ति इति चेत् तत्र उच्यते साक्षात् प्रत्यक्षतुल्ययोः इति कोशात् कोशे तावत् साक्षात् शब्दस्य प्रत्यक्षत्वं तुल्यत्वं च अर्थत्वेन उक्तः साक्षात् इत्यस्य तुल्यत्वं प्रत्यक्षत्वं च प्रत्यक्षतुल्ययोः इति अर्थः उक्तः कोशे तावत् न द्योत्यर्थः उच्यते अपितु वाच्यार्थ एव उच्यते पर्यायादीनां शब्दानां तत्र कोशेषु पाठः अतः तत्र वाच्यार्थ एव उच्यते न तु द्योत्यर्थः इत्यनेन साक्षात् प्रत्यक्षतुल्ययोः इति कोशे साक्षात् इत्यस्य प्रत्यक्षं तुल्यम् इत्यर्थद्वयदर्शनात् साक्षात् इत्यादीनाम् उपसर्गेतराणां निपातानां वाचकत्वमेव अस्तु इति प्रमाणान्तरमपि उच्यते
നമപദേന ദേവായ നമഃ ഇത്യാദോ നമസ്കാരാർത്ഥസ്യ ദാനാവസരെ ഗവേ നമഃ ഇത്യത്ര പൂജാർത്ഥസ്യ ച പ്രസിദ്ധത്വാത്. നമ ഇത്യേതത് ഇത്യയം അന്യഃ നിപാതഃ ഉപസർഗേതരः നിപാതः. തസ്യ നമോ ദേവായ ഇത്യുച്യത്തെ. തത്ര ദേവായ നമഃ ഇത്യുക്തൗ നമസ്കാരരൂപസ്യ അർത്ഥസ്യ വാച്യാർത്ഥസ്യ തത്ര പ്രതീതിഃ. ഗോഃ ദാനാവസരെ ഗവേ നമഃ ഇത്യുച്യത്തെ. തत्रापि പൂജാർത്ഥം ഗാം പൂജയതി തദാനീമുച്യത്തെ ഗവേ നമഃ ഇതി. തത്ര പൂജാർത്ഥത്വം ച നമഃ ഇത്യസ്യ സിദ്ധ്യതി. അതഃ നമഃ ഇത്യസ്യ പൂജാർത്ഥത്വം നമസ്കാരരൂപാർത്ഥത്വം ച വർത്തതെ. വാച്യാർത്ഥ ഏവ നതു ദ്യോത്യർത്ഥഃ ഇതി. ഏവം സാക്ഷാപ്രത്യക്ഷതുല്യോഃ ഇതി കോശദർശനാത് നമഃ ഇതി നിപാതസ്യ നമസ്കാരരൂപാർത്ഥവത്വം പൂജാർത്ഥം ച വർത്തതെ ഇത്യതഃ ഉപസർഗേതര നിപാതാനാം വാചകത്വമേവ അസ്തു ഉപസർഗാണാമേവ ദ്യോതകത്വം അസ്തു ഇതി നൈയായികാനാം മതം. തത്ര ഉച്യത്തെ നന തത്ര ഏവം തർഹി നിപാതാനാം പൂർവോക്തരീത്യാ സാക്ഷാത് ഇത്യാദീനാം വാചകത്വമേവ ഉച്യത്തെ തർഹി സകർമ്മകത്വം കഥം സ്യാത്. സകർമ്മകത്വ കർമ്മകത്വ വിഭാഗഃ കഥം സ്യാത്. സ്വവ്യാപാരവ്യധികരണ ഫലവാചകത്വം സകർമ്മകത്വം ഇത്യുക്തം. സ്വവ്യാപാരവ്യധികരണ ഫലവാചകത്വം സ്വശബ്ദേന ധാതോഃ ഗ്രഹണം. തഥാ ച ധാത്വർത്ഥവ്യാപാരവ്യധികരണ ഫലവാചകത്വം സകർമ്മകത്വം ഇത്യുക്തം. ഇദാനീം തു നൈയായികൈഃ ഉച്യത്തെ സാക്ഷാത്കാരരൂപ അർത്ഥഃ സാക്ഷാദിതി നിപാതസ്യ നതു കൃഞ്ഞധാതോഃ ഇതി. സാക്ഷാത്കരണരൂപ അർത്ഥഃ ഫലം താദൃശഫലം ഇദാനീം സാക്ഷാത് ഇതി നിപാതസ്യ അർത്ഥഃ നതു കൃഞ്ഞധാതോഃ അർത്ഥഃ ഇതി. ഏവം ച അത്ര കൃഞ്ഞധാതോഃ സ്വതഃ സകർമ്മകത്വേപി സാക്ഷാത് ഇതി വിശിഷ്ടസ്യ കൃഞ്ഞധാതോഃ സാക്ഷാദിതി നിപാതവിശിഷ്ടസ്യ കൃഞ്ഞധാതോഃ സകർമ്മകത്വം ന സ്യാത്. കുതഃ ന സ്യാത്? ധാത്വർത്ഥഫലവ്യധികരണ വ്യാപാരവാചകത്വ അഭാവാത്. ധാത്വർത്ഥത്വം സാക്ഷാത്കരണരൂപ അർത്ഥഃ ഇദാനീം ന ധാത്വർത്ഥസ്യ അപിതു സാക്ഷാദിതി നിപാതസ്യ. അതഃ ധാത്വർത്ഥവ്യാപാരവ്യധികരണ ഫലവാചകത്വം തത്ര നാസ്തി. ധാത്വർത്ഥവ്യധികരണ ധാത്വർത്ഥ വ്യാപാരः വർത്തते. തദ്വ്യധികരണ ഫലവാചകത്വം നാസ്തി. ഫലവാചകത്വം സാക്ഷാദിതി നിപാതസ്യേവ. ഏവം ച തത്ര സകർമ്മകത്വം ന സിദ്ധ്യതി ഇതി ചേത് തത്ര സകർമ്മകത്വലക്ഷണേ നൈയായികേന ഭേദഃ ഉച്യത്തെ. സകർമ്മകത്വലക്ഷണേ കശ്ചന വിശേഷഃ നൈയായികൈഃ ഉച്യത്തെ. സാക്ഷാത്ക്രിയതേ ഗുരുഃ ഇത്യാദൗ സാക്ഷാത് പൂർവക കൃഞ്ഞധാതോഃ സകർമ്മകത്വസിദ്ധ്യർത്ഥം സകർമ്മകത്വലക്ഷണം അന്യേന രൂപേണ ഉച്യത്തെ. സ്വസ്വസമഭിവ്യാഹൃത നിപാത അന്യതര ഫലവ്യധികരണ വ്യാപാരവാചകത്വം ഇതി. സ്വവ്യധികരണ സ്വ ഇത്യനേന ധാതുരേവ ഗൃഹ്യത്തെ. സ്വം ധാതുഃ സ്വവ്യധികരണ നിപാതഃ സ്വവ്യധികരണ നിപാതഃ സ്വം ധാതുഃ തദ്വ്യധികരണ നിപാതഃ ധാതുർവ ധാതുവ്യധികരണ നിപാതോ വ സ്വസമഭിവ്യാഹൃത സ്വസമഭിവ്യാഹൃത സ്വം ഇത്യനേന ധാതുഃ ഗൃഹ്യത്തെ. സ്വസമഭിവ്യാഹൃത സ്വസമീപം പ്രയുജ്യമാനഃ നിപാതഃ സ്വം ധാതുഃ സ്വസമഭിവ്യാഹൃത നിപാതഃ സ്വസ്യ ധാതോഃ സമീപേ പ്രയുജ്യമാനഃ നിപാതഃ തദന്യതര വ്യധികരണ ഫലവാചകത്വം തദന്യതര വ്യധികരണ ഫലവാചകത്വം. ഏവം ച
कीदृशनिर्बन्धः नास्ति, धात्वर्थव्यापारव्यतिकरणफलवाचकत्वम् इति निर्बन्धः नास्ति। धात्वर्थव्यापारव्यतिकरणफलवाचकत्वं वा धातुसमभिव्याहृत निबाधार्थ व्यतिकरणफलवाचकत्वं वा सकर्मकत्वम्। एवमुक्तौ साक्षात् क्रियते गुरुः इत्यत्र यद्यपि साक्षात्काररूपार्थः निबाधस्य न धातोः तथापि न दोषः। कुतः? धात्वर्थव्यापारव्यतिकरणफलवाचकत्वम् इति नात्र स्वीक्रियते, अपि तु धातुसमभिव्याहृत निबाधार्थ व्यतिकरणफलवाचकत्वम् इत्येव उच्यते। एवञ्च फलस्य धात्वर्थत्वे धातुसमभिव्याहृत निबाधार्थत्वे वा न दोषः। उभयत्रापि सकर्मकत्वं सिद्धमिति। न केवलं धात्वर्थव्यतिकरणफलवाचकत्वम् अपि तु धातुसमभिव्याहृत निबाधव्यतिकरणफलवाचकत्वमपि सकर्मकत्वम् इत्युक्तत्वात् धातोः फलवाचकत्व अभावेपि नास्ति दोषः। फलवाचकत्वं निबाधस्यैव अस्तु, स्वसमभिव्याहृत निबाधस्य अस्तु। कृञ्धातोः समभिव्याहृतः स्वं निबाधः, स्वं धातुः कृञ्धातुः तत्समभिव्याहृतः निबाधः साक्षात् इति तस्य अर्थः अस्तु फलं, तथापि न दोषः इति सिद्धम्। स्वस्वसमभिव्याहृत निबाध अन्यतरार्थ व्यतिकरणफलवाचकत्वं। तत्र स्वम् इत्यनेन धातोः ग्रहणं, स्वसमभिव्याहृतं धातुसमभिव्याहृतं धातोः समीपं प्रयुज्यमानः निबाधः इति च अर्थः। तद्वत् सकर्मकत्वम् इव कर्मत्वं च। कर्मत्वं व्यापारव्यतिकरणफलाश्रयत्वं कर्मत्वं, स्वधात्वर्थफलाश्रयत्वं कर्मत्वं, धात्वर्थफलाश्रयत्वं कर्मत्वम्। एवञ्च कर्मत्वसिद्ध्यर्थं फलस्य धातुजन्यत्वम् आवश्यकं। धात्वर्थफल आश्रयत्वं कर्मत्वम् इति स्वभावेन कर्मत्वम् उच्यते। तथा च फलं धात्वर्थः यथा स्यात् तदानीमेव तत्र किं स्यात्, तादृशफलाश्रयस्य कर्मत्वं स्यात्। अत्रापि परिष्कारः क्रियते। कर्मत्वं च स्वस्वसमभिव्याहृत निबाध अन्यतर अर्थफलशालित्वम् इत्याहुः। तथा च स्वार्थफलाश्रयत्वं वा कर्मत्वं, स्वसमभिव्याहृत निबाध फलाश्रयत्वं वा कर्मत्वम् इति। स्वार्थ धात्वर्थं यद् फलं तस्य आश्रयं भवति कर्म। इदानीं तु उच्यते एवमस्तु, धात्वर्थ फल आश्रयत्वं कर्मत्वमस्तु, तेन सह तस्यापि कर्मत्वमस्तु। धातु समभिव्याहृत निबाधस्य अर्थः यद् फलं तदाश्रयस्यापि कर्मत्वम् अस्तु। तथा च निबाधाश्रयस्यापि कर्मत्वं वर्तते इत्यनेन कर्मत्वविषयेपि अव्याप्तिः नास्ति, दोषः नास्ति इत्युच्यते। स्वस्वसमभिव्याहृत निबाध अन्यतर अर्थ फलशालित्वम् इत्याहुः। तन्न नैयायिकानाम् अभिप्रायो न युक्तः। कीदृश अभिप्रायः? उपसर्गाणां द्योतकत्वमस्तु, उपसर्ग भिन्नानां निबाधानां तु वाचकत्वमेव अस्तु, साक्षात् इत्यादीनां वाचकत्वम् एव इति नैयायिकैः यदुक्तं तन्न। कुतः? वैषम्ये बीजाभावात्, वैषम्ये बीजाभावात्, वैषम्ये कारणाभावात्। वैषम्यं विषमस्य भावः वैषम्यं, साम्य अभावः वैषम्यं। साम्यमेव अत्र वक्तव्यम्। उपसर्गाणाम् उपसर्गनिबाधानां च साम्यमेव वक्तव्यम्। यदि उपसर्गाणां द्योतकत्वं तर्हि उपसर्गेतरनिबाधानामपि द्योतकत्वमेव वक्तव्यम्। केषाञ्चित् द्योतकत्वम् इतरेषां तु वाचकत्वम् इत्येतदेव वैषम्यम्। वैषम्यशब्देन उपसर्गाणां द्योतकत्वम्
ഉപസർഗഭിന്നാനാം ഉപസർഗ ഇതരാണാം തു വാചകത്വം ഇത്യേതദേവ വൈഷമ്യം. താദൃശ വൈഷമ്യേ പ്രമാണാഭാവാത് പ്രമാണം നാസ്തി. ഭാഷ്യാദോ കുത്രാപി ന ദൃശ്യത്തെ ഉപസർഗാണാമേവ ദ്യോതകത്വം തദിതരേഷാം ദ്യോതകത്വം നാസ്തി ഇത്യാദി രൂപേണ ഭാഷ്യാദോ ധ്വനിതമപി ന ദൃശ്യത്തെ ഇത്യതഃ പ്രമാണം നാസ്തി. വൈഷമ്യേ ബീജാഭാവാത് വൈഷമ്യേ പ്രമാണാഭാവാത്. അനുഭൂയത ഇത്യനേന സാക്ഷാക്രിയത ഇത്യസ്യ സമത്വാത് തുല്യതൈവ തത്ര വക്തവ്യം. അനുഭൂയത ഇത്യസ്യ സാക്ഷാക്രിയത ഇത്യനേന തുല്യത വക്തവ്യ. തയോः സാമ്യമേവ വക്തവ്യം. അനുഭൂയത ഇത്യത്ര അനു യദി ദ്യോതകः തർഹി സാക്ഷാത്ക്രിയത ഇത്യത്ര സാക്ഷാത് ഇത്യസ്യാപി ദ്യോതകത്വമേവ വക്തവ്യം. സാമ്യമേവ വക്തവ്യം. നാമാർത്ഥധാത്വർത്ഥയോः ഭേദേന സാക്ഷാത് അന്വയ അഭാവാത് നിപാതാർത്ഥ ധാത്വർത്ഥയോः അന്വയസ്യൈവ അസംഭവാത്. പുനഃ ഉച്യത്തെ നിപാതാർത്ഥ ധാത്വർത്ഥയോः അന്വയസ്യൈവ അഭാവാത്. നിപാതാർത്ഥസ്യ ധാത്വർത്ഥേന സഹ അന്വയോപി അന്വയേവ ന ഭവതി അന്വയ അഭാവാത്. കിം കാരണം? തത്ര നാമാർത്ഥധാത്വർത്ഥയോः ഭേദേന സാക്ഷാത് അന്വയാഭാവാത്. നാമാർത്ഥ ധാത്വർത്ഥയോः സാക്ഷാത് ഭേദേന അന്വയഃ ന സംഭവതി ഇതി വ്യുൽപത്തിഃ. നാമാർത്ഥ ധാത്വർത്ഥയോः സാക്ഷാത് ഭേദേന അന്വയോ ന ഭവതി ഇതി വ്യുൽപത്തിഃ. അത്ര നിപാതഃ നാമ. നിപാതാനാം അവ്യയാനാം സർവേഷാം പദത്വം ആവശ്യകം. പദത്വസിദ്ധ്യർത്ഥം സുപ്തിഗന്ധം പദമിതി സുബന്ധസ്യ പദത്വം വിധീയതേ. ഏവം ച തേഷാം പദസിദ്ധ്യർത്ഥം തസ്മാത് സ്വാദിപ്രത്യയോ വക്തവ്യഃ. നിപാതാത് സ്വാദിപ്രത്യയോ വക്തവ്യഃ. തത്ര ഔത്സർഗികത്വാത് സർവത്ര പ്രഥമ ഏകവചനം ഭവതി. തസ്യ ച അവ്യയാദാപ്സുപഃ ഇതി സൂത്രേണ ലുക്ക് ഭവതി. അതഃ സുപ്പ ന ശ്രൂയതേ. തഥാപി അവ്യയാനാം നിപാതാനാം കിമസ്തി? സുബന്ധത്വമസ്തി, പദത്വം അസ്തി, നാമത അസ്തി ഇതി. എവം ച തത് ബോധവ്യമേവ. അവ്യയാനാം നാമത്വമേവ. അവ്യയാനാം നാമത്വം അസ്തി. അവ്യയാനാം നിപാതാനാം ച നാമത്വം അസ്തി. തേഭ്യഃ സ്വാദിപ്രത്യയഃ ബഹവഃ പ്രത്യയഃ ന വിഹിതാഃ. സാമാന്യേന പ്രഥമ ഏകവചനമേവ വിഹിതം. സു ഇതി പ്രത്യയഃ തസ്യ അവ്യയാദാപ്സുപഃ ഇതി ലുക്ക്. ലുകി കൃതേപി പ്രത്യയലക്ഷണേന തത്ര കിമസ്തി? നാമത്വം അസ്തി, സുബന്ധത്വം അസ്തി. അതഃ നാമപദമേവ ഭവതി നിപാതപദം. താദൃശസ്യ നിപാതപദസ്യ ധാത്വർത്ഥേന സഹ ഭേദേന അന്വയഃ ന ഭവതി. തത്ര ഭേദേന അന്വയഃ ന ഭവതി സാക്ഷാത്. സാക്ഷാത് ഇത്യുക്തത്വാത് വിഭക്തിദ്വാരേണ അന്വയഃ ഭവതി. ഷഷ്ട്യാദി വിഭക്തിദ്വാരേണ അന്വയഃ ഭവതി. സാക്ഷാത് അന്വയഃ സാക്ഷാത് ഭേദേന അന്വയഃ ന ഭവതി. അഭേദാന്വയേ എവ ഭവതി ഇത്യർത്ഥഃ. അതഃ തത്ര സാക്ഷാത് ഭേദേന അന്വയോ ന ഭവതി ഇത്യുക്തത്വാത് നിപാതാർത്ഥസ്യ ധാത്വർത്ഥേന സഹ അന്വയ ഏവ ഭവതി ഇത്യർത്ഥഃ. നാമാർത്ഥധാത്വർത്ഥയോः ഭേദേന സാക്ഷാദന്വയസ്യ അഭാവാത് നിപാതാർത്ഥധാത്വർത്ഥയോः അന്വയസ്യൈവ അസംഭവാത്. നിപാതാർത്ഥഫലാശ്രയത്വേപി ധാത്വർത്ഥാന്വയം വിനാ കർമ്മത്വ അനുപപത്തേശ്ച. തത്ര ഉക്തം സ്വസമഭിവ്യാഹൃത ഇത്യനേന. സ്വസമഭിവ്യാഹൃത ഇത്യനേന ഉക്തം നിപാതാർത്ഥ ആശ്രയസ്യാപി നിപാതാർത്ഥസ്യാപി കർമ്മത്വ ഫലത്വാത് തദാശ്രയസ്യാപി കിം സിദ്ധ്യതി? തദാശ്രയസ്യാപി കർമ്മത്വം സിദ്ധ്യതി ഇത്യുക്തം. സ്വസ്വസമഭിവ്യാഹൃത ഇത്യാദ്യുക്തരീത്യാ ഫലത്വം സാക്ഷാദതി നിപാതസ്യ അസ്തു. നിപാതാർത്ഥ ഫലസ്യ യത് ആശ്രയം തസ്യാപി കർമ്മത്വം സിദ്ധ്യതി. നിപാതാർത്ഥ ഫല ആശ്രയത്വാപി ഫലശാലിത്വസ്യാപി
कर्मत्वं वर्तते इत्युक्तम्। एवमपि तत्र धातुत्वं विना धात्वर्थत्वं विना फलत्वं कर्मत्वं वा न सिद्ध्यति इत्युच्यते। व्यापारव्यतिकरण धात्वर्थ फलाश्रयस्यैव फलशालित्वस्यैव कर्मत्वं। व्यापारव्यतिकरण फलाश्रयस्य व्यापारव्यतिकरणं यद फलं तदाश्रयस्यैव तदाश्रयस्य धात्वर्थस्य व्यापारव्यतिकरणभूतं धातुवाच्यं यद फलं धात्वर्थरूपं यद फलं धात्वर्थरूपं यद फलं तदाश्रयस्यैव कर्मत्वम्। एवं च नैयायिक उक्तरीत्या निपातस्य अर्थः अस्तु फलं तदापि तादृशफलाश्रयस्य कर्मत्वं न सिद्ध्यति। कस्यैव कर्मत्वं सिद्ध्यति? धात्वर्थभूतफलाश्रयस्यैव धात्वर्थभूतं यद फलं तदाश्रयस्यैव कर्मत्वं सिद्ध्यति। अन्यथा प्रयागाद काशीं गच्छति इत्यादौ प्रयागस्यापि कर्मत्वं स्यात् इत्युक्तं। यदि धात्वर्थं यद फलं तदाश्रयस्यैव कर्मत्वम् इति न उच्यते तर्हि प्रयागाद काशीं गच्छति इत्यत्र यथा काश्याः कर्मसंज्ञा तद्वत् प्रयागस्यापि कर्मसंज्ञा स्यात् इत्युक्तं। तथा हि उत्तरदेशसंयोगानुकूलव्यापारः काशीसंयोगानुकूलव्यापारः गमधातोः अर्थः। यदि काशीसंयोगः स्यात् तर्हि प्रयागाद वियोगः आवश्यकः। तथा च प्रयागाद वियोगोऽपि गमधातोरर्थः स्यात्। तदानीं प्रयागस्यापि कर्मत्वं स्यात्। यदि धात्वर्थफल आश्रयत्वं कर्मत्वम् इति न उच्यते तर्हि धात्वर्थफल आश्रयत्वं कर्मत्वं धात्वर्थफलशालित्वं कर्मत्वम् इति न उच्यते तर्हि प्रयागाद काशीं गच्छति इत्यत्र काश्याः इव प्रयागस्यापि कर्मत्वापत्तिः। कुतः? काशीगमनं काशीसंयोगः गमधातोरर्थः। काशीसंयोगे किम् आवश्यकं? प्रयागाद वियोगोऽपि आवश्यकः। अतः प्रयागस्य अपि कर्मत्वापत्तिः। धात्वर्थफलशालित्वम् इत्युक्तौ तु धात्वर्थफलशालित्वं धात्वर्थफलाश्रयत्वम् इत्युक्तौ तु गमधातोः वियोगो नार्थः। काश्यात्र प्रयागाद वियोगः भवति। तादृशवियोगः कस्य अर्थो न भवति? गमधातोः अर्थः न भवति। संयोगमेव गमधातोः अर्थः। अतः धात्वर्थ इति अवश्यं वक्तव्यं। धात्वर्थं यद् फलं तदाश्रयत्वम् इति अवश्यं वक्तव्यम्। तथा च स्वस्वसमानाधिकरण निपातार्थ फलशालित्वं कर्मत्वम् इत्युक्तावपि कस्य कर्मत्वं न सिद्ध्यति? गुरोः कर्मत्वं न सिद्ध्यति। गुरोः कर्मत्वसिद्ध्यर्थं फलस्य धात्वर्थत्वमेव आवश्यकम्। एतदेव उक्तं भवति। फलस्य धात्वर्थत्वमेव आवश्यकं भवति इति। निपातार्थफलाश्रयत्वेपि धात्वर्थ अन्वयं विना कर्मत्व अनुभवत्यश्च। इदानीम् एवं च किमुक्तं भवति? उपसर्गाणां तदितरनिपातानां च द्योतकत्वम् एव। उपसर्गाणां द्योतकत्वं तदितरनिपातानां वाचकत्वम् इति नैयायिकैः यदुक्तं तन्न समीचीनं। तत्र वैषम्ये प्रमाणं नास्ति। समानत्वमेव वक्तव्यं। साक्षात्क्रियते गुरुः इत्यस्य अनुभूयते सुखमित्यनेन साम्यमेव वक्तव्यं। तुल्यदैव वक्तव्यम् इत्युक्तम्। इदानीं कैश्चित् वैयाकरणैः निपातानां निपातानां वाचकत्वे वक्ष्यमाणप्रकारेण केचन दोषाः भवन्ति इति उच्यते। तत्तु दोषान् प्रदर्श्य तत्तु न सम्भवति। तादृशदोषाः वाचकत्वपक्षेऽपि न सम्भवन्ति
इति अत्र प्रतिपाद्यते। द्योतकत्वमेव अस्माभिः वैयाकरणैः स्वीकृतः। तथापि वाचकत्वपक्षे उक्तदोषाः वर्तन्ते। अतदितर अन्येऽपि केचन दोषाः अन्यैः वैयाकरणैः उच्यते, शाब्दिकैरेव उच्यते। तादृशदोषान् अत्र प्रतिपाद्य तेषां निरासः क्रियते। तादृशदोषाः न भवन्ति इति उच्यते। यदपि केचित् शाब्दिकाः निपातानां वाचकत्वे शोभनसमुच्चयः इति वद शोभनश्च इत्यापत्तिः। च इति निपातस्य समुच्चयः अर्थः। तथा च शोभनः समुच्चयः इत्युच्यते। तत्र समुच्चयः इत्यर्थे च इति निपातो वर्तते इत्यतः निपातस्य वाचकत्वं तर्हि च इति निपातस्य समुच्चयवाचकत्वम् अस्ति। तर्हि च इति निपातस्य समुच्चयवाचकत्वम् अस्ति। तर्हि शोभनसमुच्चयः इति वक्तव्ये शोभनश्च इति प्रयोगापत्तिः इति प्रयोगः आपद्येत इति कैश्चित् उच्यते इति। तद्वत् खडस्य समुच्चयः इति वद खडस्य च इत्यापत्तिः। खडस्य समुच्चयः तत्रापि समुच्चयः इति वक्तव्ये च इति निपातः समुच्चयवाचकः इत्यतः खडस्य च इति प्रयोगापत्तिः इत्युच्यते। तथा च कैश्चित् वैयाकरणैः किमुच्यते? च इति निपातस्य समुच्चयवाचकत्वम् अस्ति। अतः समुच्चयः इति वक्तव्ये तत्र सर्वत्रापि च इत्यस्य प्रयोगः स्यात्। तथा च खडस्य समुच्चयः इति वक्तव्ये खडस्य च इति प्रयोगः स्यात्। शोभनः समुच्चयः इति वक्तव्ये शोभनः च। समुच्चयः इति यत्र वक्तव्यं तत्र सर्वत्रापि समुच्चयवाचकत्वं पर्यायवत् समुच्चयः इति वक्तव्ये च इति प्रयोगः स्यात् इति दोषः कैश्चित् उक्तः। तन्न तादृशदोषः न भवति। अस्माभिरुच्यते निपातानां द्योतकत्वमेव इति। तथापि भवद्भिः यः दोषः इदानीम् उक्तः तादृशदोषः न भवति इति वक्तव्यम् इति ग्रन्थकारः। तन्न शब्दशक्तित्वा स्वभावेन निपातैः स्वार्थस्य परविशेषणत्वेनैव बोधनेन विशेषण अन्वय अप्रसंगात् षष्ठ्य अप्राप्तश्च। निपातस्य शब्दशक्ति स्वभावेन निपातैः स्वार्थस्य परविशेषणत्वेनैव बोधनेन निपातस्य शब्दशक्त्या शब्दस्वभावेन निपातस्य परविशेषणत्वम् एव। निपातः परनिष्ठ विशेष्यता निरूपित विशेषणस्यैव बोधकः। निपातशब्दः परनिष्ठ अन्यनिष्ठ विशेष्यता निरूपित विशेषणस्यैव बोधकः। निपातशब्दः विशेषणमेव बोधयति न तु निपातशब्दस्य विशेषणत्वेनैव अन्वयः भवति न तु विशेष्यत्वेन अन्वयः भवति इत्यर्थः। निपातः स्वसमभिव्याहृत अन्यपदनिष्ठ विशेष्यता अन्यपदनिष्ठाया विशेष्यता तन्निरूपित विशेषणत्वमेव तस्य भवति निपातस्य भवति न तु अन्यपदनिष्ठ विशेषणता निरूपित विशेष्यता न भवति। अन्यपदनिष्ठ स्वसमभिव्याहृतपदनिष्ठ विशेषणता निरूपित विशेष्यत्वं तु कस्य न भवति अत्र निपातपदस्य न भवति। तथा च निपातपदस्य सर्वथापि किं भवति विशेषणत्वमेव भवति। एवं निपातपदस्य द्योतकत्वेपि वाचकत्वेपि तस्य विशेषणतायां नास्ति संशयः। विशेषणत्वमेव तत्र तस्य इति न संशयः। अतः तस्य
शोभनः समुच्चयः इत्यत्र शोभनः च इति उच्यमाने च इत्यनेन च इत्येतत् च इत्यस्य शोभनः समुच्चयः इति वक्तव्ये शोभनश्च इति वक्तव्यं स्यात् इति उक्तं। तत्र च इति निपातस्य समुच्चयपदार्थे अन्वयो न भवति। कुतः? समुच्चयः इति विशेषणं, तत्र च इत्येतदपि विशेषणं, विशेषणस्य विशेषणान्तरे अन्वयो न भवति। विशेषणस्य विशेषणान्तरे अन्वयः न भवति। न हि भिक्षुको भिक्षुकान्तरं याचते सत्यन्यस्मिन् अभिक्षुके इति भाष्यकारेण उच्यते। न हि भिक्षुको भिक्षुकान्तरं याचते सत्यन्यस्मिन् अभिक्षुके। अन्यस्मिन् अभिक्षुके सति अन्यस्मिन् प्रभौ सति भिक्षुकः अन्यं भिक्षुकं न याचते। तद्वत् विशेषणस्य अन्यः विशेषणं न भवति। विशेषणम् अन्यस्मिन् विशेषणे न अन्वेति। अतः शोभनः च इत्यत्र स्वयं विशेषणभूतः च इत्येतत् शोभनमिति विशेषणे न अन्वेति। शोभनमिति तत्र विशेषणं, समुच्चयस्य विशेषणं, तस्मिन् विशेषणे च इति विशेषणं न अन्वेति। अतः तादृशप्रयोगः न भवति। एवं खडस्य च इत्यत्रापि तत्र खडस्य इति षष्ट्यपि न भवति इत्युच्यते। खडस्य इति षष्ट्यपि न भवति। कुतः? तत्र षष्टिप्रयोगे तत्र सम्बन्धः आवश्यकः। स्वस्वामिभावादिसम्बन्धः अत्र नास्ति। अतः शेषषष्ठ्या अत्र षष्टिः वक्तव्या। तत्र शेषत्वसम्बन्धोऽपि न स्यात्। विशेषणस्य अन्यस्मिन् विशेषणे अन्वय अभावात् तत्र सम्बन्ध एव नास्ति। सम्बन्ध अभावात् किं न स्यात्? षष्टिप्रयोगोऽपि न स्यात्। एवञ्च कैश्चिदवैयाकरणैः यदुक्तं समुच्चयः इत्यर्थे च इत्यस्य प्रयोगः स्यात्, खडस्य समुच्चयः इत्यत्र षष्टिप्रयोगः स्यात् इति उक्तं, तन्न भवति। समुच्चयपदार्थे च इति पदार्थस्य अन्वयो न भवति। च इति पदार्थः विशेषणं, समुच्चयोपि विशेषणं, विशेषणं विशेषणे न अन्वेति, विशेष्ये एव अन्वेति। एवञ्च अत्र अन्वय एव भवति। अन्वयाभावात् षष्ट्यपि न भवति इति पूर्वोक्तदोषः नास्ति इति। षष्ठिप्रयोगः न भवति इत्युक्तं। तत्र च उदाहरणान्तरमपि उच्यते। किञ्च खडं पडं च पश्येत्यादौ खडमित्यस्य क्रियायामेव अन्वयः। अत एव ततो द्वितीय खडं समुच्चयवन्तं पडं पश्येति बोधः। खडं पडं च पश्य इत्यत्र तु तत्र चकारः वर्तते। समुच्चयार्थे चकारः तत्र वर्तते, तस्य द्योतकत्वमेव वर्तते। तत्र खडं पडं च पश्य इत्यादौ खडमित्यस्य प्रथमं क्रियायाम् अन्वयः। क्रियायामेव अन्वयः इत्युक्तत्वात् प्रथमं पडपदात् पूर्वमेव खडपदस्य क्रियायाम् अन्वयः। तत्र प्रथमं खडपदस्य वर्तमानत्वात् खडं पडं च इत्यत्र खडपदस्य प्रथमं वर्तमानत्वात् तस्य प्रथमं क्रियायाम् अन्वयः। तथा च दर्शनक्रियां प्रति खडस्य कर्मत्वात् कर्मणि द्वितीया इति तत्र द्वितीया जाता खडं पश्य इति। खडं पश्य इति। तदनन्तरम् एवञ्च कोऽर्थः? खडं समुच्चयवन्तं पडं पश्य इति बोधः। खडं समुच्चयवन्तं पडं पश्य इति द्वितीया एव भवति। खडस्य इत्यादि नास्ति। खडं समुच्चयवन्तं पडं पश्य इति बोधः जायते। तदनन्तरं समुच्चयस्य प्रतियोग्य आकाङ्क्षायां सन्निहितत्वात् खडस्य प्रतियोगित्वं तदेव इदानीम् अस्माभिः उक्तं। पश्य इत्युच्यते। किं दर्शनीयम् इति आकाङ्क्षायां खडस्य समीपस्थत्वात्, समीपस्थत्वम् अत्र प्रथमप्रयोगः। खडं पडम् इति पश्चात् प्रयोगः। तथा च खडशब्दस्य
क्रियायामन्वयः दर्शनक्रियायामन्वयः दर्शनक्रियायाः कर्म भवति घटम् अतः तत्र प्रथमं द्वितीयाविभक्तिः जाता प्रथमं द्वितीयाविभक्तिः जाता तदनन्तरं पश्चात् तत्र किं न भवति षष्टिप्राप्तिः नास्ति षष्टिः न भवति प्रथमं द्वितीय जाता तदनन्तरं पुनः षष्टिविभक्तिः न भवति समुच्चयस्य प्रतियोग्याकाङ्क्षायां सन्निहितत्वात् घटस्य प्रतियोगित्वं तदपि बोद्धव्यं प्रतियोगिवाचकादेव षष्टिः भवति न तु अनुयोगिवाचकात् इति घटस्य प्रतियोगित्वं पठेतु समुच्चयस्य भेदेन अन्वयो पठेतु समुच्चयस्य भेदेन अन्वयः पठे समुच्चयस्य भेदेन अन्वयः न तु पठस्य समुच्चये अभेदेन अन्वयः विशेषणत्वेन अन्वयः पठस्य समुच्चये अभेदेन विशेषणत्वेन अन्वयो न भवति समुच्चयस्य पठे भेदेन अन्वयः भवति अन्वयो न तु पठस्य समुच्चये इति क्व षष्ट्यापादनं तत्र षष्टिप्राप्तेः कारणमेव नास्ति प्रतियोगिवाचकादेव षष्टिः भवति प्रतियोगिवाचकात् घटशब्दात् अत्र पूर्वमेव द्वितीया जाता अतः पश्चात् षष्टिप्राप्तिः नास्ति पठस्य तु अनुयोगित्वं पठस्य दर्शनं प्रति अनुयोगित्वम् एव अनुयोगिवाचकात् किं न भवति षष्टिः न भवति इत्यतः पठशब्दादपि षष्टिप्राप्तिः नास्ति यद्यपि भेदेन अन्वयः अस्ति तदापि षष्टिप्राप्तिः नास्ति एवं च घटस्य च इति षष्टिप्रयोगः स्यादित्युक्तं तद् निरस्तम् इदानीं घटं पटं च पश्य इत्यस्य शाब्दबोधः अत्र उक्तः भवति एवं च नामार्थयोः अभेदान्वयव्युत्पत्तिस्तु निपात अतिरिक्त विषय न तु नामार्थयोः अभेद अन्वयव्युत्पत्तिस्तु निपात अतिरिक्त नामार्थयोः अभेदान्वयः इति व्युत्पत्तिः निपात अतिरिक्त नामार्थयोः अभेदान्वयः नामार्थयोरभेदान्वयः व्युत्पन्नः इत्युच्यते नामार्थयोः अभेदान्वयः व्युत्पन्नः इत्युच्यते इदानीं तु किमुक्तं पठेतु समुच्चयस्य भेदेन अन्वयः इत्युक्तं पठेतु समुच्चयस्य भेदेन अन्वयः इत्युक्तं तथा च कथं भेदेन अन्वयः भवति निपातस्यापि समुच्चयस्य चकारस्य निपातस्यापि नामार्थत्वं पठस्यापि नामार्थत्वं तथा च नामार्थयोरभेदान्वयः व्युत्पन्नः इत्युक्तौ पठशब्दे समुच्चयस्य कथं भेदेन अन्वयः इति चेत् नामार्थयोः अभेदान्वयः इति यत् उक्तं तद् निपातातिरिक्तपदस्यैव इति निपातपदस्य तु भेदेनापि अन्वयः भवति इति अस्य वैपरीत्यं पश्चात् उच्यते तत्र वक्ष्यामि इदानीं तु किं बोद्धव्यं निपात अतिरिक्तपदानामेव नामार्थयोरभेदान्वयः इति व्युत्पत्तिः इति एवं स्थिते निपातानां वाचकत्वं नास्ति इत्युक्तौ स्वभावतः तेषाम् अर्थवत्वं नास्ति समीपस्थस्य पदस्य शक्तिबोधकत्वमेव शक्तिद्योतकत्वमेव तेषाम् अस्ति इत्युक्तौ निपातानां प्रातिपदिकत्वं न स्यात् अर्थवत् अथादुरप्रत्ययप्रातिपदिकम् इत्युच्यते इदानीम् उक्तं निपातानाम् अर्थवत्वं नास्ति वाच्यार्थवत्वं नास्ति यदि निपातानाम् अर्थवत्वं नास्ति तर्हि तेषां प्रातिपदिकत्वं न स्यात् स्वाद्युत्पत्तिः न स्यात् तेषां पदत्वं न स्यात् प्रयोगोऽपि न स्यात् अपदस्य प्रयोगः इत्युच्यते अतः पदत्वं न स्यात् प्रयोगोऽपि न स्यात् प्रयोगः अनुपपन्नः स्यात्
इति चेत् तत्र उच्यते निपादानाम् अर्थवत्वमपि द्योत्यर्थम् आदायैव शक्तिलक्षणा द्योतकता अन्यतमसम्बन्धेन बोधकत्वस्यैव अर्थवत्वात् निपादानाम् अर्थवत्वमपि तेषाम् अर्थवत्वम् अस्त्येव तद् कथं भवति द्योत्यर्थम् आदायैव अर्थवत्वं निपादानाम् अर्थवत्वं द्योत्यर्थम् आदायैव यद्यपि तेषां शक्तिः नास्ति तेषां बोधकत्वं नास्ति वाच्यार्थः नास्ति तथापि द्योत्यर्थमादाय तेषाम् अर्थवत्वं प्रातिपदिकसंज्ञादिकञ्च भवति। तदानीं संशयः शक्तिलक्षण अन्यतरबोध्यस्यैव पदत्वम् अर्थवत्वम् इति चेत् तथा न शक्तिलक्षण व्यञ्जन अन्यतम अर्थस्यापि अन्यपद बोध्यस्यापि किमस्ति अर्थवत्वम् अस्ति। तथा च यथा शक्ति अर्थबोधकत्वं यथा लक्षणयार्थबोधकत्वं तद्वत् व्यञ्जनया एव द्योतकता द्योत्यर्थत्वेनापि अर्थवत्वं वर्तते। एवं द्योत्यार्थकत्वं स्वीकृत्य निपादानाम् अर्थवत्वं प्रातिपदिकसंज्ञा तदनुकूलकार्याणि च भवन्ति इत्यर्थः। शक्तिलक्षणा द्योतकत्व अन्यतरसम्बन्धेन बोधकत्वस्यैव अर्थवत्वात् नञ् समासे उत्तरपदार्थप्राधान्यं द्योत्यर्थम् आदाय एव अयं विषयः पश्चात् प्राधान्येन वक्ष्यते तदत्र तिष्ठतु। नञ् समासे उत्तरपदार्थप्राधान्यं द्योत्यर्थ अपेक्षा एव प्रतिष्ठते इत्यत्र तिष्ठतिरेव गतिवाची धातूनाम् अनेकार्थत्वात् तत्र कदाचित् उपसर्गस्य वाचकत्वमस्ति इति अस्माकं बुद्धिः स्यात्। कुतः स्था गतिनिवृत्तौ इति धातुः स्था गतिनिवृत्तौ गतिनिवृत्तिरेव स्था धातोः अर्थः। देवदत्तः तिष्ठति इत्युक्तौ तत्र गतिनिवृत्तिरेव उच्यते। परन्तु प्रतिष्ठते इत्युक्तौ तु गच्छति गमनाय आरम्भः इत्यर्थः सिद्ध्यति। प्रतिष्ठते इत्युक्तौ तु गमनरूपार्थः सिद्ध्यति। अतः एतादृशः गमनरूपः अर्थः प्र इत्युपसर्गस्य इत्यस्माकं कदाचित् बुद्धिः स्यात्। तस्य निरासः अत्र क्रियते। केषाञ्चित् शब्दानां प्रयोगे अस्माकं बुद्धिः स्यात् अत्र एतादृश अर्थः निपातस्य कुत्र तिष्ठति इत्युच्यते प्रतिष्ठते इत्युच्यते। तिष्ठति इत्यत्र स्था गतिनिवृत्तौ इति धातुः इत्यनेन गतिनिवृत्तिरेव अर्थः। प्रतिष्ठते इत्युक्तौ तु गतिरेव अर्थः। अतः गतिरूप अर्थः तत्र प्र इत्युपसर्गस्य प्र इति निपातस्य इति बोधः स्यात्। तदपि नास्ति। सर्वत्रापि धातूनाम् अनेकार्थत्वात् अर्थभेदः कस्य न भवति निपातस्य न भवति धातोरेव भवति इति तदेव उच्यते। प्रतिष्ठते इत्यत्र तिष्ठतिरेव गतिवाची तिष्ठति पूर्वोक्तरीत्या स्थिभानिर्देशः तिष्ठति तस्य स्था धातुः इत्यर्थः। स्था धातुरेव गतिवाची स्था गतिनिवृत्तौ इति यद्यपि उच्यते तथापि तादृशस्था धातुरेव अत्र गतिमपि उच्यते। यः धातुः गतिनिवृत्तिम् उच्यते स धातुरेव गतिवाची अपि भवति गतिमपि उच्यते इत्यर्थः। गतिवाची धातूनाम् अनेकार्थत्वात् प्रशब्दस्तु तदर्थगत्याद्यगतित्वस्य द्योतकः। सर्वत्रापि निपातः द्योतकः। अत्रापि प्र इत्येतद् स्था धातुनिष्ठ गतित्वस्य द्योतकः भवति। गतित्वं स्था धातुनिष्ठमेव तस्य द्योतक एव भवति प्र इत्येतद् प्र इति निपातः। तत्र च भुवादयो धातवः इति सूत्रभाष्यं प्रमाणं।
भुवादयो धातवः इति सूत्रभाष्ये इदमेव तिष्ठति प्रतिष्ठते इत्यादि उदाहरणमेव गृहीत्वा भाष्यकारेण उच्यते अनेकार्थाः धातवः। तत् कथमिति चेत् वब् वभिः वब् धातुः प्रकीरणार्थे वर्तते। प्रकीरणं बीजानां प्रकीरणं तस्मिन् अर्थे वब् धातुः वर्तते। सः धातुः छेदनार्थेपि वर्तते। केशश्मश्रु वपति इति धातूनाम् अनेकार्थत्व प्रतिपादनाय भाष्यकारेण इदम् उदाहरणं दत्तम्। अनेकार्थाः धातवः भवन्ति। यथा वब् धातुः प्रकीरणे अर्थे धातुपाठे पठितः तस्य छेदनार्थत्वमपि वर्तते। कुत्र? केशश्मश्रु वपति इत्यत्र वपते इत्यत्र छेदनार्थत्वमपि वर्तते इति। तद्वद् अत्रापि तिष्ठतिरेव तत्र उदाहरणत्वेन दीयते। तद्वद् अत्रापि तिष्ठति स्थाधातुः यद्यपि गतिनिवृत्त्यर्थे धातुपाठे पठितः तथापि गत्यर्थेपि वर्तते। एवं च गमनरूपार्थः गमधातु स्थाधातोरेव तद्योतकत्वमेव प्रा इति उपसर्गस्य निपातस्य इत्यर्थः। अतएव धातुपूर्वं साधनेन युज्यते पश्चादुपसर्गेणेति सिद्धान्तितम्। अतएव धातुः पूर्वम् अत्र बहु वक्तव्यं वर्तते। अतएव धातुः पूर्वं साधनेन युज्यते पश्चादुपसर्गेण इति सिद्धान्तितम्। प्रथमं धातुः उपसर्गेण युज्यते पश्चाद साधनेन इति वा प्रथमं धातुः साधनेन युज्यते पश्चाद उपसर्गेण इति वा साधुः इति वा वक्तव्यं। को वा सिद्धान्तः इति संशयः जातः। तत् पश्चात् पुनरपि वक्तव्यं वर्तते। एवं च कः संशयः? उपसर्गः वर्तते, धातुः वर्तते, तदनन्तरं साधनं कारकं कारकवाच्यशब्दाः वर्तन्ते। तत्र पूर्वं धातुः उपसर्गेण युज्यते पश्चात् कारकेण साधनेन इति वा वक्तव्यं। पूर्वं धातुः साधनेन युज्यते पश्चात् उपसर्गेण इति वा वक्तव्यम् इति संशये तत्र एकपक्षः उक्तः। पूर्वं धातुः साधनेन युज्यते पश्चात् उपसर्गेण इति। प्रथमं धातुः साधनेन युज्यते पश्चात् उपसर्गेण। तत्र कारणमपि उच्यते। प्रथमं धातुः साधनेन युज्यते, साधनं हि क्रिया निर्वर्तयति इत्यादि वक्ष्यते इति सिद्धान्तितम्। साधनं कारकं तत्प्रयुक्तकार्येण साधनशब्दस्य कारकमित्यर्थः। तथा च कारकेण युज्यते इत्युक्तौ साधनप्रयुक्त तत्तद् कार्येण युज्यते। पश्चात् उपसर्गेण उपसर्गसंज्ञकशब्देन उपसर्गेण इत्यस्य उपसर्गसंज्ञकशब्देन प्रापरा इत्यादिना वा साक्षात् इत्यनेन वा वि इत्यनेन वा इत्यादि उपसर्गसंज्ञकशब्देन अन्वयः इति। तत्र हि भाषे पूर्वं धातुः उपसर्गेण युज्यते पश्चात् साधनेन इति नैतत्सारं। पूर्वं धातुः साधनेन युज्यते पश्चात् उपसर्गेण साधनं हि क्रिया निर्वर्तयति ताम् उपसर्गो विशिनष्टि इति उक्तं। तत्र तिष्ठतु। प्रथमं धातुः साधनेन प्रथमं धातुः उपसर्गेण युज्यते पश्चात् साधनेन इत्युक्त्वा नैतत्सारम्। सारमित्यस्य अत्र सिद्धान्त इत्यर्थः। तथा च पूर्वं धातुः उपसर्गेण युज्यते पश्चात् साधनेन इति यदा भवता उक्तं तन्न सारं तन्न सिद्धान्तः। पुनः कथं वक्तव्यं? पूर्वं धातुः साधनेन युज्यते पश्चात् उपसर्गेण इति वक्तव्यं। पूर्वं धातुः साधनेन युज्यते पश्चात् उपसर्गेण स एव सिद्धान्तः इति। कुतः? साधनं हि क्रियां निर्वर्तयति। करोति इति कारकं, करोति क्रिया निर्वर्तयति इति कारकं। तथा च यस्य क्रियानिर्वर्तकत्वम् अस्ति, यस्य क्रियानिर्वर्तकत्वम् अस्ति तस्यैव कारकत्वं। कारकं क्रियां निर्वर्तयति। अतः क्रियायाः
केन अन्वयः कारकेण तत्कृत कारककृत कार्येण अन्वयः पश्चादेव उपसर्गेण। एवञ्च भिन्न भिन्न अभिप्रायः। कैश्चित् उच्यते प्रथमं पूर्वं धातुः उपसर्गेण युज्यते पश्चात् कारकेण इति। तदानीं सिद्धान्तेन उच्यते न इदत् सारम् अयं न सिद्धान्तभूतः। पूर्वं धातुः साधनेन युज्यते पश्चात् उपसर्गेण। कुतः? साधनं हि क्रियां निर्वर्तयति इति। एतावत्। यत्त्वसौ सत्यमेव एतत्। किं सत्यं? पूर्वं धातुः साधनेन युज्यते पश्चात् उपसर्गेण। कुत इति चेत् साधनं हि क्रियां निर्वर्तयति इति भवता यदुक्तं सत्यम् एवमेतत्। एतत् एवमेव। किम् एवमेव? पूर्वं धातुः साधनेन युज्यते पश्चात् उपसर्गेण। कुतः? कारकं हि क्रिया निर्वर्तयति इति यद्यदुक्तं तत्सर्वम् एवमेव सत्यमेव। सत्यम् एवमेव एतत्। यस्त्वसौ धातूपसर्गयोः अभिसम्बन्धः तम् अभ्यन्तरं कृत्वा धातुः साधनेन युज्यते। यस्तु यः तु यः पक्षः असौ धातूपसर्गयोः अभिसम्बन्धः। धातूपसर्गयोः अभिसम्बन्धः धातुना उपसर्गेण सह यः सम्बन्धः तदाश्रयं कार्यं किञ्चित् वर्तते। धातूपसर्गयोः अभिसम्बन्धः तम् अभ्यन्तरं कृत्वा तं धात्वर्थे अन्तर्भावयित्वा। उपसर्गयोगे यदि यत्किञ्चित् कार्यं भवति तादृशं कार्यं धात्वर्थे एव अभ्यन्तरं कृत्वा धात्वर्थस्य धातोः अवयवत्वेन गृहीत्वा। धातोः अवयवत्वेन न हि धातोः अर्थत्वेन गृहीत्वा अभिसम्बन्धः तम् अभ्यन्तरं कृत्वा धातावेव अन्तर्भावयित्वा पश्चात् साधनेन योगः साधनेन युज्यते। अवश्यं चेतत् एवं वक्तव्यं तत् अत्र तिष्ठतु। इदानीम् अत्र किं वक्तव्यम् इति चेत् तत्र प्रथममुच्यते अत्र यत्र किञ्चित् नास्ति तादृशकार्यमपि अत्र वक्तव्यं। पूर्वं धातुः उपसर्गेण युज्यते पश्चात् साधनेन इति एकपक्षः। पूर्वं धातुः साधनेन युज्यते पश्चात् उपसर्गेण इति द्वितीयपक्षः। पूर्वं धातुः उपसर्गेण युज्यते पश्चात् साधनेन इत्यङ्गीकृत्य उपसर्गसाधनयोगम् आश्रित्य जायमानस्य कार्यस्य अन्तरङ्गत्वम् उक्तम्। पूर्वं धातुः साधनेन युज्यते पश्चात् उपसर्गेण इत्येतं मतमाश्रित्य धातु साधनयोः योगः अन्तरङ्गः इति च उक्तम्। एवञ्च अन्तरङ्गबहिरङ्गभावेपि संशयः स्यात्। पूर्वं धातुः उपसर्गेण युज्यते पश्चात् साधनेन इति स्वीकृते उपसर्ग धातु निमित्तककार्यस्य अन्तरङ्गत्वम् उपसर्ग धातु साधनयोगस्य च बहिरङ्गत्वम्। पूर्वं धातुः साधनेन युज्यते पश्चात् उपसर्गेण इत्युक्तौ तु धातु साधनयोगस्य कार्यस्य अन्तरङ्गत्वम् उपसर्गयोगस्य तु बहिरङ्गत्वम् इत्यादि वैपरीत्यं तत्र जायते। तत्र कस्य साधुत्वं कथं तत्र परिहारः विरोधपरिहारः वक्तव्यः इति चेत् उभयस्यापि साधुत्वं वक्ष्यते। तत्र प्रथमं तावत् प्रथमं धातुः साधनेन युज्यते पश्चात् उपसर्गेण इति स्वीक्रियते। तदपि आवश्यकमेव। अत एव प्रत्येति अध्ययनम् इत्यादि रूपं सिद्ध्यति। प्रत्येति अध्ययनम् इत्यादि। प्रत्येति प्रा इत्युपसर्गः प्रा इत्युपसर्गपूर्वकः इण् धातुः लट् प्रथमवर्ष एकवचनं प्रा
ഈ തി കർത്തരി ശപ്പ് പ്രാ ഈ ആ തി ഗുണേ പ്രാ ഈ പ്രതി പ്രതി ഈ ഏതി പ്രാ ഇതി ഉപസർഗ പ്രതി ഇതി ഉപസർഗ പ്രതിപൂർവക ഇൺ ധാതോഃ ലട്ട് പ്രഥമപുരുഷ ഏകവചനം പ്രാ ഈ തി ശബി ഗുണേ ച കൃതേ പ്രാ ഈ തത്ര പ്രാ ഏതി പ്രാ ഏതി തത്ര ഏതി പ്രഥമം ധാതോഃ ഉപസർഗേണ യുജ്യത്തെ ഇത്യുച്യത്തെ തർഹി പ്രതി ഇത്യുപസർഗസ്യ ഇൺ ധാതോഃ തത്ര പ്രതി ഇ ഇത്യനയോഃ പൂർവം അന്വയേ സവർണദീർഘ പ്രാപ്തിഃ പ്രാ ഇ ഇത്യനയോഃ പൂർവം അന്വയേ തത്ര സവർണദീർഘ പ്രാപ്തിഃ പ്രഥമം സാധനേന യോഗേതു പ്രതി ഇ തി ഇതി സ്ഥിതേ ഗുണേ പ്ര ഏതി ഇതി ജാതേ തദനന്തരമേവ ഏതി ഇത് ഇഷ്ടരൂപേ സിദ്ധേ തദനന്തരമേവ പ്രതി ഇത്യനേന യോഗഃ യണാദേശേ പ്രത്യേതി ഇത് ഇഷ്ടം രൂപം ച സിദ്ധ്യതി एवं च प्रथमं पूर्वं धातुः उपसर्गेण युज्यते इत्युच्यते तर्हि प्रति इति इति स्थिते प्रथममेव उपसर्गेण योगमाश्रित्य तत्र सवर्णदीर्घः स्यात् अतः सवर्णदीर्घे सति इष्टं रूपं न सिद्ध्यति प्रथमं गुणे प्रति एति इति जाते यणादेशे प्रत्येति इति रूपं तादृशरूपसिद्ध्यर्थं पूर्वं धातुः साधनेन युज्यते इति स्वीकर्तव्यम् तद्वदेव अध्ययनं नैरध्ययनम् इत्यादि स्वीकारात् इत्यादि परिभाषन्ति शेखरे उच्यते अध्ययनम् इक् अध्ययने इति धातुः सः नित्यम् अधिपूर्वः अधि इ इति तस्मात् नुल् अनादेशः अधि इ अन अधि इ अन इ अन इत्यत्र अयादेशे गुणे अयादेशे अयन अधि अयन इत्येको एणचेति एणादेशे अध्ययनम् इति रूपं तत्र प्रति इ लुट् प्रति इ अन प्रति इ अन इति स्थिते यदि पूर्वं धातुः उपसर्गेण युज्यते तर्हि प्रति इ इत्यत्र पूर्वोक्तरीत्या एव सवर्णदीर्घ आपत्तिः अतः प्रथमं धातोः साधनयोगः आवश्यकः साधनयोगेन अयनम् इति जाते प्रति इत्यनेन योगे यणादेशे प्रत्ययनम् इति इष्टरूपं सिद्ध्यति तथा च किम् उक्तं प्रत्येति प्रत्ययनम् इत्यादि इष्टरूपसिद्ध्यर्थं पूर्वं धातुः साधनेन युज्यते पश्चादुपसर्गेण इति वक्तव्यम् पूर्वं धातोरुपसर्गयोगे सवर्णदीर्घे अनिष्टरूपापत्तिः इति साधुः एवं च कस्य साधुत्वं पूर्वं धातुः साधनेन युज्यते पश्चादुपसर्गेण इत्यस्य साधुत्वम् एवमस्तु एवं स्वीक्रियताम् प्रथमं धातुः साधनेन युज्यते पश्चादुपसर्गेण इति स्वीक्रियताम् एवं स्थिते उपास्यते गुरुः इति रूपं कथं सिद्ध्यति उपास्यते गुरुः आस उपवेशने इति धातुः अकर्मकः आस उपवेशने इति धातुः अकर्मकः तत्र तस्य अकर्मकत्वेपि उप इत्युपसर्गपूर्वस्य सकर्मकत्वम् अदेव उपास्यते गुरुः इति गुरोः कर्मत्वं सिद्ध्यति गुरोः कर्मत्वम् उपास्यते गुरुः इति कर्मणि प्रयोगः तथा च तस्य सकर्मकत्वं तथा च अकर्मकः आस उपवेशने इति धातुः कथं सकर्मकः स्यात् इति संशयः तद्वारणाय पूर्वं धातुः उपसर्गेण युज्यते पश्चात् साधनेन इति स्वीकर्तव्यम् प्रथमं धातुरुपसर्गेण युज्यते तथा च तत्र उप इति उपसर्गेण योगे सकर्मकत्वं सिद्ध्यति तदनन्तरं तत्र साधनेन योगः तदानीमेव इष्टप्रयोगः सिद्ध्यति तस्यापि साधुत्वं वर्तते
तथा च पूर्वं धातोः साधनेन युज्यते पश्चादुपसर्गेण इत्यस्य साधुत्वं वर्तते। पूर्वं धातुः उपसर्गेण युज्यते पश्चात् साधनेन इत्यस्यापि साधुत्वं वर्तते। कथम् उभयोरपि विरोधं विना साधुत्वं सिद्ध्यति इति अत्र विचारितं वर्तते। उभयोरपि परस्परविरोधं विना कथं साधुत्वं सिद्ध्यति इति। तत्र पूर्वं धातुः साधनेन युज्यते इत्यस्य उपसर्गयोगेन यद्यद् विशिष्टं कार्यं भवति तादृशकार्यं धात्वर्थे एव अन्तर्भावयित्वा प्रथमं केन योगः? साधनेन योगः। पश्चात् उपसर्गेण योगः इत्यस्य उपसर्गशब्देन योगः इत्यर्थः। तथा च प्रथमं धातुः साधनेन युज्यते पश्चात् उपसर्गेण इत्यस्य उपसर्गमाश्रित्य यद्यद् कार्यम् आवश्यकं तादृशं कार्यं तादृशार्थवत्वम् अथवा उपसर्गद्योत्यर्थवत्वं क्रियायामेव धातावेव अन्तर्भावयित्वा तस्य साधनेन योगः। तदेव उच्यते प्रथमं धातुः उपसर्गेण युज्यते पश्चात् साधनेन। तत्र उपसर्गेण योगः नास्ति, उपसर्गद्योत्यर्थेनैव योगः। अदेव उच्यते उपसर्गद्योत्यार्थं धातावेव अन्तर्भावयित्वा केन योगः? साधनेन योगः। अयमेव अर्थः पूर्वं धातुः उपसर्गेण युज्यते पश्चात् साधनेन इत्यस्य। प्रथमं धातुः साधनेन युज्यते पश्चात् उपसर्गेण इत्यस्य तु प्रथमं धातुः साधनेन युज्यते पश्चात् उपसर्गशब्देन इत्यर्थः। तथा च उभयोरपि साधुत्वं सिद्ध्यति। प्रथमं धातुः साधनेन युज्यते प्रथमं धातुः उपसर्गेण युज्यते इत्यस्य उपसर्गद्योत्यर्थेन युज्यते। अतः उप इत्युपसर्गयोगात् आस् धातोः आत्मा आस् धातोः सकर्मकत्वं सिद्ध्यति। उपास्यते गुरुः इति रूपं च सिद्ध्यति। तदनन्तरं तादृशमर्थं धात्वर्थे एव अन्तर्भावयित्वा धातोरेव ईदृशः अर्थः इति बोधयित्वा धातोः साधनेन योगः। प्रथमं साधनेन योगः पश्चात् उपसर्गेण इत्यस्य उपसर्गशब्देन इत्यर्थः। अदेव प्रत्येति अध्ययनम् इत्यादिरूपं सिद्ध्यति। अन्यथा तत्र सवर्णदीर्घः प्राप्नोति। एवञ्च उभयोर्पक्षयोः साधुत्वं वर्तते। यद्यपि उभयोर्पक्षयोः साधुत्वं वर्तते तत्रापि उपसर्गद्योत्यर्थस्य धातावेव अन्तर्भवनम् आवश्यकम्। एवम् अन्तर्भूतम् अर्थमपि स्वीकृत्य साधनेन योगः पश्चात् उपसर्गेण उपसर्गशब्देन योगः इति।